ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य हल्सन्धिप्रकरणं पठन्तः स्मः। हल्सन्धिप्रकरणस्यास्य अस्माकं क्रमे 21 पाठः गतपाठः प्रवृत्तः। तस्मिन् 21 पाठे वयं सर्वादौ तत्र नृम्पे इति सूत्रस्थं विचारं समापितवन्तः। तस्य नृः पाहि इत्यादीनि 5 उदाहरणानि यानि सिद्ध्यन्ति तेषु ऋत्वं नृम्पे इत्यनेन क्रियते इति अस्माभिः तत्र दृष्टं। पुनश्च एषु एव 5 उदाहरणेषु कुप्वोः कफ्पौ च इत्यनेन सूत्रेण उपधमानीयत्वस्य अपि च विसर्गत्वस्य विधानं क्रियते इति अस्माभिः पठितं। तत्र कवर्गे पवर्गे च विसर्जनीयस्य क्रमात् जिफामूलीयः उपधमानीयश्च भवति इति तस्य सूत्रार्थः। पक्षे विसर्गोऽपि भवति इति तत्र अस्माभिः चकारग्रहणसामर्थ्यात् विसर्गः इत्यस्यापि अनुवर्तनं भवति इति तत्र दृष्टम्। तत्र च कश्चन विशेषः नृः पाहि इत्यवस्थायां विसर्जनीयस्य सः इत्यनेन विसर्गस्य स्थाने सकारादेशः प्राप्तः भवति, परन्तु तत्प्रबाध्य प्रकृते कुप्वोः कफ्पौ च इति प्रवर्तते। अतः सकारादेशस्तु न भवति। तच्च येन न प्राप्ते यो विधिरारभ्यते स तस्य अपवादः इति अपवादलक्षणं पुरस्कृत्य प्रवर्तते। तत्रैव यथा विसर्जनीयस्य सः इत्यस्य कुप्वोः कफ्पौ इति सूत्रम् अपवादः भवति, तथा तत्सूत्रं शरपरे विसर्जनीयः इत्यस्य अपवादः न भवति। कुतः? यतः वासः क्षौमम् इत्यादिषु तत्र निश्चयेन यस्य प्राप्तिः भवति, अवश्यं यस्य प्राप्तिः भवति शरपरे विसर्जनीयः, तत्र कुप्वोः कफ्पौ च इत्यस्य अन्येषु उदाहरणेषु शरपरे विसर्जनीयः इत्यस्य अवश्यतया प्राप्तिः न भवति। शरपरे विसर्जनीयः इत्यस्य कुप्वोः कफ्पौ च इति अपवादः तदा एव अस्माभिः अङ्गीकर्तुं शक्यते यदि शर्परे विसर्जनीयः इति कुप्वोः कफ्पौ च इत्यस्य अखिलेऽपि क्षेत्रे प्राप्तं स्यात्, परन्तु कः करोति इत्यादिषु प्रयोगेषु शर्परे विसर्जनीयः इति न प्रवर्तते इति कृत्वा अस्य अवश्यं प्राप्तिः वक्तुं न शक्यते। एकत्र अवश्यं प्राप्तिः अङ्गीकुर्मः वासः क्षौमम् इत्यादिषु, परन्तु अन्येषु उदाहरणेषु अस्य अवश्यतया प्राप्तिः न भवति इति कृत्वा येन न प्राप्ते इत्यादिलक्षणस्य अत्र अप्रवृत्य तत्र कुप्वोः कफ्पौ च इति सूत्रं शर्परे विसर्जनीयः इत्यस्य सूत्रस्य अपवादः न भवति। तेन वासः क्षौमम् इत्यादिषु जिह्वामूलीयत्वं न भवति विसर्गात् ककारे परतः, परन्तु तत्र शर्परे खरि परतः विसर्जनीयस्य विसर्जनीयः एव भवति, न तु अन्यत् इति नियमस्य उपस्थित्या वासः क्षौमं कः सरुः इत्यादीनि उदाहरणानि एव तत्र विसर्गयुक्तानि एव तत्र उदाहरणानि भवन्ति इति ससिद्धान्तम् अस्माभिः गतपाठे पठितम्। ततश्च कानाम्रेडिते इति सूत्रं पठितं। तत्र किम् इति शब्दस्य पुल्लिङ्गे प्रथमाविभक्तेः द्विवचने कान् इति यद्रूपं भवति
तस्य यः नकारः तस्य नकारस्य रुः भवति कदा आम्रेडिते परतः। ततः तत्र कान् इत्यत्र कान् इत्यस्य रुत्वं विधीयते। तत्र कांस्कान् इत्यवस्थायां सस्य रुत्वं विसर्गादिकं कृत्वा अनुनासिकपक्षे अनुस्वारपक्षे च स्थितिः या अस्माकं सविधे लब्धा भवति। तत्र विसर्जनीयस्य सः इत्यस्य प्राप्तौ सत्यां कुप्वोः कः पौच इत्यनेन विसर्जनीयस्य सः इत्यस्य बाधः क्रियते। परन्तु कुप्वोः कः पौच इत्यनेन जिह्वामूलीयत्वम् अपि अत्र नेष्टम्। इति कृत्वा प्रकृते अन्यथा तत्र काः कान् इति अनिष्टः प्रयोगः स्यात्। पक्षे विसर्गः अपि स्यात्। काः कान् यदि तत्र कुप्वोः कः पौच इत्यस्य सूत्रस्य प्रवृत्तिः स्यात् तर्हि अतः कुप्वोः कः पौच इत्यस्यापि बाधनाय तत्र सम्पुङ्कानां सो वक्तव्यः इति वार्तिकम् आरभ्यते। अतः तत्र कानग्रहणसामर्थ्यात् सम्पुङ्कानां कान् इति ग्रहणं कृतं। कानग्रहणसामर्थ्यात् तत्र कुप्वोः कः पौच इत्यस्य बाधः भवति, तस्य प्रवृत्तिः न भवति, अपि तु सम्पुङ्कानाम् इत्यनेन वार्तिकेन तत्र विसर्गस्य सत्वमेव भवति। अतः कांस्कान् इति संहितायां रूपं भवति। यदि तु संहिता न विवक्षिता तर्हि तु कान् कान् इति पृथक्तया अपि वक्तुं शक्नुमः। परन्तु सन्धेः यदि विवक्षा तर्हि तु केवलः सकारः एव अत्र विसर्गस्य स्थाने भवति इति अस्माभिः तत्र बुद्धौ स्थापनीयम्। इति एतावान् विषयः अस्माभिः गतपाठे पठितः। अयञ्च एकविंशः पाठः गतपाठः सम्पन्नः। अधुना हल्सन्धिप्रकरणस्यास्य तत्र द्वाविंशः पाठः आरब्धः भवति। अस्मिन् द्वाविंशे पाठे वयं कांस्कान् इति प्रयोगसम्बद्धं विचारम् इतोपि पठामः। नाम प्रकारान्तरेणापि तत्र सत्वं शक्यते इति कश्चन विचारः अग्रे इदानीं करिष्यते। तत्र व्याख्याता अग्रिमे विचारे प्रवेशयन्नस्ति अस्मान्। तत्र कथयति किं कथयति, वस्तुतस्तु सम्पुङ्कानाम् इति वार्तिके कान् इति निष्फलम्। एतावता कृतः विचारः सम्यक् बुद्धौ स्थापनीयः गतपाठे। इदानीम् अस्माभिः अग्रे प्रवेशः क्रियमाणः अस्ति। किं कथयति, सम्पुङ्कानां सो वक्तव्यः इत्यस्मिन् वार्तिके कान् ग्रहणं खलु कृतं तन्निष्फलं, तस्य प्रयोजनं नास्ति, निष्प्रयोजकम्। कथं निष्प्रयोजकं तत् प्रतिपादयति। यद्वा इति, नाम अथवा, यद्वा अर्थात् अथवा अर्थात् सम्पुङ्कानां सो वक्तव्यः इत्यनेन सकारः कृतः खलु, सकारः उक्तः खलु। सः सकारः प्रकारान्तरेणापि सिद्ध्यति। तर्हि अथवा सः प्रकारः कः, अथवा तत् प्रकारान्तरं किं, येन कांस्कान् इत्यत्र सकारविधानं सिद्ध्यति। यदि प्रकारान्तरेणापि सिद्ध्यति तर्हि प्रकृते वार्तिके कान् ग्रहणं न कर्तव्यम् इति विषयः इदानीम् आरब्धः वर्तते। अतः तत्र सूत्रम् आरभ्यते। किं, कस्कादिषु च इति।
सूत्रे 2 पदे स्तः। तत्र अस्मिन्नेव पादे अष्टमाध्यायस्य 3. पादे एव 48 इदं सूत्रं भवति। एवं खलु? तत्र द्वे पदे कस्कादिषु इति सप्तमी विभक्तेः बहुवचनं च इति अव्ययपदम्। कस्क आदौ येषां ते कस्कादयः, तेषु कस्कादिषु। समीचीनम्। एषा निमित्तसप्तमी नास्ति, अर्थात् तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषायाः अत्र उपस्थितिर्नास्ति। सूत्रस्य अर्थकरणादपि पूर्वं वयं पश्यामः यत् अस्मिन् गणे के शब्दाः वर्तन्ते पठिताः। तदर्थम् आचार्येण सूत्रकारेण रचितं एतद् गणपाठं वयं पश्यामः। अत्र गणे पठितान् शब्दान् एकवारम् अहं पठामि, भवन्तः शृण्वन्तु अथवा अनुवदन्तु। कस्कः, कौतस्कुतः, भ्रातुष्पुत्रः, शुनस्कर्णः, सद्यस्कालः, सद्यस्क्रीः, साद्यस्कः, कांस्कान्, सर्पिष्कुण्डिका, धनुष्कपालं, बहिष्पलं, बर्हिष्पलं, यजुष्पात्रम्, अयस्कान्तः, तमस्काण्डः, अयस्काण्डः, मेदस्पिण्डः, भास्करः, अहस्करः इति कस्कादिः आकृतिगणः। अर्थात् एषः आकृतिगणः भवति। आकृतिगणः च नाम कः इति शकन्ध्वादिषु पररूपं वाच्यम् इत्यत्र अस्माभिः स्फुटीकृतं भवतु। इदानीं सूत्रार्थः ज्ञेयः। तदर्थं प्रकृते किं किम् अनुवर्तते तद् उच्यते। इतः पूर्वं समीपे एव एकं सूत्रं पठ्यते, इणः षः। तत्र व्याख्याता कथयति इणः इत्यनुवर्तते, नाम तस्मात् सूत्रात् इणः इत्यस्य अनुवर्तनं भवति। इणः इति पञ्चम्यन्तं, तच्च प्रकृते पञ्चम्यन्तं स्वीक्रियते। ततः विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते। ततः कथयति कस्कादिषु इति विषयसप्तमी इति पूर्वमपि मया उक्तम्। एषा निमित्तसप्तमी नास्ति, एषा विषयसप्तमी अस्ति। कस्कादिगणे इणः परस्य विसर्गस्य षः स्यात् इत्यर्थः। नाम कस्कादिगणे तत्र इण् प्रत्याहारस्थ, नाम कस्कादिगणे पठिताः ये शब्दाः तेषु इण् प्रत्याहारस्थः कश्चन वर्णः दृश्यते यदि, तस्मात् इण् प्रत्याहारस्थात् वर्णात् परस्य सकारस्य षकारः भवति। नैव, विसर्गस्य षकारः भवति इति एकः अर्थः। अग्रे किं कथयति पश्यामः। सोपदादौ इत्यतः सः इति प्रथमान्तम् अनुवर्तते। तत्रैव समीपे भवन्तः अष्टाध्यायीं पश्यन्ति यदि, तत्रैव पूर्वं सोपदादौ इति सूत्रं, ततः सः इति अनुवर्तते प्रथमान्तम्। समीचीनम्। अग्रे उच्यते कस्कादिषु अनिणः परस्य विसर्गस्य सत्वं स्यात्। तदेवं वाक्यद्वयं सम्पद्यते। अवगतं किल? नाम प्रकृते कस्कादिषु च इत्यत्र विद्यमानान् शब्दान् दृष्ट्वा एव प्रकृतसूत्रस्य द्विविधः अर्थः समुत्पन्नः वर्तते। वाक्यद्वयापन्नः अर्थः समुत्पन्नः भवति। एकः अर्थः कस्कादिगणे इण् प्रत्याहारस्थात् वर्णात् परतः, अथवा कस्कादिगणे ये शब्दाः पठिताः तेषु शब्देषु इण् प्रत्याहारस्थात् वर्णात् परतः यदि विसर्गः वर्तते तर्हि तस्य षकारः, मूर्धन्यषकारः इति आदेशः भविष्यति।
यदि तेषु एव शब्देषु केषुचित् अनिणः परतः यदि सकारः वर्तते अर्थात् क्षन्तव्य विसर्गः वर्तते अर्थात् इण् भिन्नात् वर्णात् परतः विसर्गः यदि अस्ति तर्हि तस्य विसर्गस्य स्थाने तु सकारः एव भविष्यति। नाम षत्वविधानमपि एतेन क्रियते विसर्गस्य, सत्वविधानमपि एतेन सूत्रेण क्रियते, परन्तु षत्वस्य सत्वस्य च निमित्ते भेदः वर्तते। विसर्गः यदि इण् प्रत्याहारात् परतः तदा एव तस्य षत्वं, सः विसर्गः यदि अनिण् प्रत्याहारात् परतः अर्थात् अनिण् वर्णात् परतः अर्थात् इण् भिन्नात् वर्णात् परतः यदि तर्हि तस्य तत्र सकारादेशः एव भवति इति उच्यते। तदेव उक्तवान् तदेवं वाक्यद्वयं सम्पद्यते। कथं तदेव कारणं तत्र कथयति यद्मया अधुनैव उक्तं कस्कादिषु तथा विधानामेव कृतषत्वसत्त्वानां निर्देशात् अयं विषयविभागः। एवं किल, नाम तेषु तादृशाः एव शब्दाः दृश्यमानाः वर्तन्ते, तथाविधाः एव दृश्यमानाः वर्तन्ते। यत्र इणः परतः षकारः दृश्यमानः वर्तते, इण् भिन्नात् परतः सकारः दृश्यमानः वर्तते। अतः तान् शब्दान् दृष्ट्वैव वयं तत्र जानीमः आम् इण् प्रत्याहारात् परतः आचार्येण षत्वविधानं कृतं वर्तते, तच्च तत्र गणे स्पष्टीभविष्यति। एवं किल, तर्हि कृतषत्वसत्त्वानां निर्देशात् अयं विभागः। नाम तत्र क्वचित् सत्त्वं क्वचित् षत्वं दृश्यते, अतः अपि च क्व षत्वं दृश्यते क्व सत्त्वं दृश्यते, तस्य कानि कानि निमित्तानि सन्ति इति सर्वं दृष्ट्वा वयं तत्र विषयविभागं कुर्मः, वाक्यद्वयम् अत्र सूत्रार्थत्वेन प्राप्नुमः इति कथयति। समीचीनम्। अस्तु, अग्रे कथयति अः कः पयोरपवाद इति मूले उक्तं खलु। अः कः पयोरपवादः, तत्र अग्रे कथयति अः कः पयोः इत्युपलक्षणं कुप्वोः इति विहितविसर्गस्यापि इति। नाम अः कः पयोः अर्थात् कुप्वोः कः पौ च इत्यनेन सूत्रेण विधीयते यः जिह्वामूलीयः, विधीयते च यः उपधमानीयः, तयोः द्वयोः अपि अयम् अपवादः भवति। कः? कस्कादिषु इति। पुनः अः कः पयोः इत्यत्र इति यद् मूले उक्तं तद् कुप्वोः कः पौ च इत्यनेन विसर्गस्यापि उपलक्षणं भवति। अर्थात् तस्यापि तद् विसर्गस्यापि निषेधस्य ज्ञापनं करोति, ज्ञापयति, अथवा तस्य निषेधमपि अत्र ग्राहयति। अतः न केवलस्य कुप्वोः कः पौ च इत्यनेन विधीयमानस्य जिह्वामूलीयस्य उपधमानीयस्य वा निषेधः अत्र भवति, परन्तु प्रकृते तेनैव सूत्रेण कुप्वोः कः पौ च इत्यनेन एव सूत्रेण पाक्षिकस्य विसर्गस्यापि अयं सम्पुङ्कानां क्षन्तव्यः कस्कादिषु च इति सूत्रम् अपवादः भवति इत्युच्यते। समीचीनम्। अग्रे कथयति अन्यस्य तु स इति, नाम सूत्रार्थं पश्यन्तु। एषु अर्थात् कस्कादिगणे पठितेषु शब्देषु इणः उत्तरस्य विसर्गस्य शः स्यात्, नाम इणः परतः यः विसर्गः तस्य षत्वं भवति इति। अन्यस्य तु सः, तदभिन्नः यः वर्तते वर्णः तस्य तु सकारादेशः एव भवति इति अस्माभिः पूर्वं सूत्रार्थः दृष्टः एव। वाक्यद्वयापन्नः विधानद्वयापन्नः तत्र निमित्तकश्च सूत्रार्थः अस्माभिः पूर्वमपि चर्चितः, मूले अपि सरलतया उक्तः एव वर्तते।
समीचीनं। व्याख्याता अत्र किमपि कथयति, अन्यस्य तु स इति, अर्थात् अग्रे कथयति प्रकृते विसर्गस्य इणः परत्वाभावान् न षत्वम् इति। इणः परतः यः विसर्गः नास्ति, इणभिन्नात् परतः यः विसर्गः वर्तते तस्य षत्वं न, किन्तु सत्वम् इत्यर्थः, नाम सकारादेशः एव तस्य भवति इति। समीचीनम्। अग्रे कथयति कांस्कान् इति अनुनासिकपक्षे रूपम्। मम पुस्तके कांस्कान् इत्यत्र यथा वाक्यस्य अस्य आरम्भः जातः तत्र कथयति अनुनासिकपक्षे रूपं, परन्तु लेखनदोषवशात् उपरि अनुस्वारः एव अस्ति, अतः तम् अनुनासिकं कुर्वन्तु। तत्र तेम् आकारम् अनुनासिकं कुर्वन्तु, अङ्कन्या अनुनासिकचिह्नं तत्र स्थापयन्तु। यदि तु भवतां पुस्तके पाठः सम्यक् अस्ति तर्हि तु नास्ति क्लेशः। समीचीनं। ततः कथयति कांस्कान् इति अनुस्वारपक्षे रूपम्। समीचीनं। तर्हि पश्यन्तु भवन्तः, नाम अयं शब्दः अस्मिन् गणपाठे अन्तर्भाव्यते, आकृतिगणः सः। अतः क्वचित् गणपाठेषु अयं शब्दः साक्षात् दृश्यते, क्वचिन्न दृश्यते। क्वचिन्न दृश्यते इत्यत्र कारणमेव इदं यत् अयं गणः आकृतिगणः वर्तते। शिष्टान् प्रयोगान् दृष्ट्वा अथवा एवं जातीयान् प्रयोगान् दृष्ट्वा अत्र वयं तेषाम् अन्तर्भावं कर्तुं शक्नुमः इत्यर्थः। समीचीनम्। आम्, तर्हि अत्र भवन्तः पश्यन्ति, यदा खरवसानेर्विसर्जनीयः इत्यनेन विसर्गः खलु लब्धः, सः कस्मात् परतः वर्तते इति चेत् अनुनासिकपक्षे आकारात् परतः वर्तते, अनुस्वारपक्षे अनुस्वारात् परतः वर्तते। अनुनासिकपक्षे अनुनासिकः आकारः अपि इण् न भवति, अनुस्वारः अपि इण् न भवति। अतः उभयत्रापि अनिणः परतः एषः विसर्गः वर्तते। अतः अस्य कस्कादिषु च इत्यत्र गणपाठे विद्यमानत्वात् सत्वम् उच्यते। अतः कांस्कान् इति सिद्ध्यति। समीचीनम्। तदेव इदानीम् अग्रे उच्यते। तर्हि अस्माभिः ज्ञातम् एतावता, नाम एवमपि प्रकारान्तरेण अत्र सत्वं शक्यते। तेन अत्रैव तस्य अन्तर्भावः उच्यताम्। सम्पूङ्कानां सो वक्तव्यः इत्यत्र सत्त्वविधानाय कानग्रहणं न क्रियताम् इति कश्चन एषः ध्वनिः अपि ग्रन्थकारस्य अत्र लब्धः भवति। तद्विषये व्याख्याता अन्ते कथयिष्यति, नाम एतत् सूत्रस्य व्याख्यानान्ते कथयिष्यति। भवतु। अग्रे कथयति अथ कस्कादिगणं पठति, नाम कस्कादिगणे ये शब्दाः वर्तन्ते तेषां पाठं करोति। कस्क इति तत्र मूले पश्यन्तु, कस्कः, कौतस्कुतः, सर्पिष्कुण्डिका, धनुष्कपालम् इत्यादयः ये अस्माभिः यदा पूर्वं गणपाठः पठितः तस्मिन् गणे पठितान् कांश्चन शब्दान् चित्वा अत्र पठन् अस्ति। तत्र व्याख्याता एकैकस्य विषये कथयन् अस्ति। कस्कः कथयति वीप्सायां द्वित्वे, वीप्सायां द्वित्वविधानं वयम् अग्रे पठिष्यामः। सर्वस्य द्वे नित्यवीप्सयोः इत्यादि सूत्रपठनवेलायां द्विरुक्तप्रकरणे इति पूर्वमपि उक्तम्। अतः तेन अत्र कः कः एवं रीत्या द्वित्वं क्रियते। कः इति पदस्य तत्र कथयति वीप्सायां द्वित्वे पूर्वखण्डः कः, प्रथमः कः इति शब्दः, अकारात् परस्य विसर्गस्य सत्वम्। अकारात् परतः
यः विसर्गः तस्य सत्वं भवति, तस्य सकारादेशः भवति, अतः कस्कः इति रूपं सिद्धं भवति। तस्य व्यवहारकाले प्रयोगः अपि दृश्यते, श्रूयते, अस्माभिः कर्तुमपि शक्यते। भोः अद्य विद्यापीठं प्रति कस्कः नागतवान्, नाम कः नागतवान् इत्यर्थः। अग्रे व्याख्याता कथयति, कः कोऽत्र भोः इति प्रयोगे तु संहिताविरहात् सत्त्वाभावः इति। अस्मिन् प्रयोगे तु सत्त्वं न दृश्यते खलु, एवमपि प्रयोगः दृश्यते। कथं? कः कोऽत्र भोः इति चेत् तत्र संहिता नास्ति, वाक्ये तु सा विवक्षाम् अपेक्षते इति खलु अस्माभिः पठितं वर्तते। नाम वाक्यं चेत् तत्र संहिता विवक्षाधीनं, प्रयोक्तुः विवक्षाधीनं। यदि वयं विवक्षामः तर्हि संहितां कुर्मः, न विवक्षामः तर्हि संहितां न कुर्मः, एवं खलु। अतः अत्र संहितायाः विवक्षाभावे संहितायाः अभावः, संहितायाः अभावः इति कृत्वा संहिता सम्बद्धं कार्यं सन्धिकार्यमपि अत्र न भवति। इदञ्च सूत्रं किं? कस्कादिषु इति सूत्रं संहितायाम् इति अधिकारे पठितं वर्तते। अतः संहितायामेव एतेनापि सन्धिकार्यं कर्तुं शक्यते। सन्धिकार्यं च विसर्गस्य सत्त्वविधानं प्रकृते वर्तते। आम्, यदि अस्माभिरेव संहिता अत्र न विवक्षिता तर्हि कः कोऽत्र भोः, तत्र कः इत्यादिः प्रयोगः अपि साधुः। संहिता यदि कर्तुम् इष्टा तर्हि तु कस्कः इत्येव, न तत्र विसर्गः न च तत्र जिह्वामूलीयः। समीचीनम्। ततः अग्रे उच्यते, नाम तत्र कथयति कुतः संहिताविरहात् सत्त्वाभावः तत्र प्रमाणयति। कस्कादिषु च इत्यस्य तयोर्यिवावचसंहितायाम् इति संहिताधिकारस्थत्वात् इत्याहुः। तत्र भवन्तः इतः पूर्वं यदि पश्यन्ति अष्टाध्यायीं, तत्र सूत्रं पठ्यते तयोर्यिवावचसंहितायां, तस्मात् सूत्रात् संहितायाम् इत्यस्य अधिकारः अत्र लब्धः भवति। तस्मिन् अधिकारे इदं सूत्रं कस्कादिषु च इति पठितं वर्तते। अतः कृत्वा एव अत्र विसर्गस्य अस्माभिः सत्त्वविधानम् अथवा षत्वविधानं यद् वर्तते तत् संहितायां गम्यमानायामेव कर्तव्यम्, असंहितायां तु तन्न भवति इति। संहिता च अस्माभिः ज्ञायते, परः सन्निकर्षः संहिता इति। समीचीनम्। इदानीम् अग्रिमः शब्दः कश्चन पठितः अत्र मूले एव ग्रन्थकारेण, कौतस्कुतः। तद्विषये व्याख्याता कथयति। किं कथयति पश्यन्तु। कौतस्कुत इति कथयति, वीप्सायां द्विर्वचने कुतः कुतः आगतः इत्यर्थे तत आगतः इत्यण, एवं खलु। कुतः इति प्रसिद्धम् अव्ययं भवति। किं शब्दात् तसि प्रत्ययविधाने सति कस्मात् इत्यस्मिन् अर्थे तस्य प्रयोगः क्रियते। कुतः कुतः आगतः इत्यस्मिन् अर्थे तत्र कुतः कुतस् इति कृतद्वित्वात् शब्दात् ततः आगतः इत्यस्मिन् अर्थे अणप्रत्ययः भवति। सम्यक् का स्थितिः भवति? कुतः कुतस् अण। यद्यपि पूर्वमपि अस्माभिः कुतस् इत्येव मूलशब्दः स्वीकर्तुं शक्यते। कुतः इति अव्यये मूलशब्दः कः? कुतस् इति। अतः कुतस् कुतस् अण
समीचीनम्। आदिवृद्धिः तत्र तद्धितेषु चामादेः इति एकं सूत्रमग्रे पठिष्यते। तेन प्रथमः यः कु अस्ति तत्र यः उकारः अस्ति तस्य स्थाने औ इति वर्णः आगच्छति। केन? तद्धितेषु चामादेः इत्यनेन। का स्थितिः जायते? कौतस् कुतस् अ। समीचीनं। ततः तत्र प्रथमः यः सकारः वर्तते खलु मध्ये कुतस् इत्यस्य, प्रथमस्य कुतस् इत्यस्य, तस्य रुत्वं भवति। रुत्वानन्तरं विसर्गः भवति। ससजुषोरुः इत्यनेन रुत्वं, विसर्गः च केन? खरवसानयोर्विसर्जनीयः। सम्यक्। तस्मात् परतः ककारः अस्ति, अतः नाम अपरस्य कुतस् इत्यस्य ककारः अस्ति, अतः तस्य तत्र जिह्वामूलीयत्वं विसर्गस्य प्राप्यमाणः आसीत्। नाम तस्मिन् परतः, तस्मिन् ककारे परतः यः मध्ये विसर्गः लब्धः प्रथम कुतस् इत्यस्य सकारस्य, यस्य उकारस्य अस्माभिः आदिवृद्धिः कृता वर्तते, तस्य विसर्गस्य कुपोः कः पौच इत्यनेन संहितायामपि जिह्वामूलीयः पाक्षिकश्च विसर्गः प्राप्यमाणः अस्ति। तत्प्रबाध्य प्रकृते कस्कादिषु च इत्यनेन सूत्रेण सकारः एव तस्य विधीयते, तस्य विसर्गस्य। अतः का स्थितिः जाता अधुना? कौतस् कुतस् अण्, अणः अ अवशिष्यते। कौतस् कुतस् अ। तदनन्तरम् अग्रे व्याख्यातारं पश्यन्तु किं कथयति। अव्ययानां भमात्रेटि लोपः इति एकं वयं वार्तिकम् अग्रे पठिष्यामः। तस्य अर्थः कः? यानि अव्ययानि भवन्ति तेषां भसंज्ञा यदि भवति तदा तेषां टेः लोपः भवति। अतः अणप्रत्यये परतः कौतस् कुतस् इत्यत्र यत् कुतस् इति अव्ययं वर्तते, नाम द्वितीयः कुतस् इति शब्दः, तस्यापि अव्ययत्वमेव वर्तते खलु। संहितस्यापि अव्ययत्वमेव वर्तते, नाम उभयोः समासस्य अथवा उभयोः कृतद्वित्वस्यापि अव्ययत्वमेव वर्तते। समीचीनं। तर्हि प्रकृते तस्य भसंज्ञा अस्ति। अण इति प्रत्यये परतः सः भसंज्ञां प्राप्नोति। कथं भसंज्ञां प्राप्नोति इति चेत् भसंज्ञाविषयं वयं तत्र अग्रे शब्दाधिकारप्रकरणे पठिष्यामः। तत्र यचिभम् इति सूत्रं पठिष्यते। सद्यः तस्य भसंज्ञा अस्ति इति चिन्तयन्तु, इत्येव बुद्धौ स्थापयन्तु। तस्य विस्तरेण विवरणं शब्दाधिकारे भविष्यति, अर्थात् षड्लिङ्ग् प्रकरणे भविष्यति। आम्, तर्हि अग्रे किम्? एतेन वार्तिकेन केन? अव्ययानां भमात्रेटि लोपः। तर्हि कौतस् कुतस् इति यद् अव्ययं वर्तते तस्य टिभागः कः भवति इति चेत् अचोन्त्यादिटि इति स्मरामः। तर्हि कौतस् कुतस् इत्यत्र अन्ते यः अस् इति श्रूयते सः टिभागः, तस्य टिसंज्ञा। अतः तस्य लुक् भवति। एतेन वार्तिकेन किम् अवशिष्टं? कौतस् कुत् मेलनेन कौतस् कुता। समीचीनं। ततः सुप्रत्ययः, तस्य रुत्वं विसर्गः कौतस् कुतः इति रूपं सिद्धं भवति। एवं किल? ततः आम्,
अत्र एकम् अवधानं कर्तव्यं। किं तद् नाम, कृतद्वित्वस्य अव्ययत्वं नास्ति। पृथक् पृथक् विद्यमानस्य एव कुतः कुतः इत्यस्य अव्ययत्वम् अस्ति। कृतद्वित्वस्य तु प्रकृते अव्ययत्वं यदि स्वीक्रियेत तर्हि कौतस् कुतः इति रूपं न स्यात्। तत् कुतः? पश्यन्तु, विशिष्टः कश्चन विचारः अस्ति अत्र, वयं विचारयितुं शक्नुमः। तन्नाम, कृतद्वित्वस्य प्रकृते अव्ययत्वं यदि स्वीक्रियेत तर्हि एका अत्र आपत्तिः, एका समस्या वर्तते। का समस्या? कौतस् कुतस् इत्यत्र अस्माभिः तद्धितप्रत्ययः खलु कृतः, अणप्रत्ययः। कृतद्वित्वात् अणप्रत्ययः कृतः। तद्धितप्रत्ययान्तत्वात् प्रकृते नाम अणप्रत्ययः यः कृतः अस्माभिः, तादृशाः अण् प्रत्ययान्ताः अव्ययभूताः न भवन्ति। अत्र तद्धितशक्त्याः प्रवेशकारणात्, अथवा क्षन्तव्यः, तद्धितवृत्तेः प्रवेशकारणात्, तद्धितार्थस्य ग्रहणाच्च अस्य अव्ययत्वम् अपगतं भवति। अव्ययत्वं तु तदा एव यदि कुतः केवलः एतावानेव विशेष अर्थः यदि तत्र स्वीक्रियेत। प्रकृते तु कुतः इदानीं कुतः कुतः इति अर्थः नास्ति, परन्तु कुतः कुतः यः आगतः भवति सः कौतस् कुतः भवति, अथवा कुतः कुतः ये आगताः भवन्ति ते कौतस् कुताः भवन्ति। अतः प्रकृते अणप्रत्ययान्तत्वात्, तथागतः इत्यस्मिन् अर्थे खलु अणप्रत्ययः कृतः। अत्र तद्धितान्तः एषः यः शब्दः भवति सः शब्दः विशेषणशब्दः सम्पन्नः भवति। यथा भवान् कौतस् कुतः आगतः, तर्हि सः भवान् यः अस्ति सः कौतस् कुतः अस्ति। अतएव तत्र मम शङ्का कुतः जाता इति चेत्, यदा अस्माभिः टेः लोपः कृतः, अणः अकारः तत्र तेन सह मेलितः, तर्हि कौतस् कुत इति शब्द इति रूपं सिद्धं खलु। तर्हि यदि तस्य अव्ययत्वमेव स्यात् तर्हि तस्मात् पुनः सुप्रत्ययः यदा अस्माभिः क्रियते तस्य सुप्रत्ययस्य अव्ययादाप्सुपः इत्यनेन लोपः स्यात्। तर्हि यथा च, हि, वा इत्यादिषु अव्ययेषु विभक्तिः न श्रूयते, तत्रापि अव्ययादाप्सुपः इत्यनेनैव खलु विभक्तेः लुक् अथवा सुपः लुक्। तद्वत् अत्रापि विभक्तेः लुक् स्यात्, कौतस् कुत इति श्रवणं स्यात्, परन्तु प्रयोगः कः अपेक्षितः? कौतस् कुतः इत्येव तत्र प्रयोगः अपेक्षितः। अतः अणप्रत्ययान्तः कौतस् कुतः इति यः शब्दः तस्य अव्ययत्वं नास्ति। तत्र वीप्सायां यद्वित्वं कृतं कृतद्वित्वात् ययोः द्वित्वं कृतं तयोः तु अव्ययत्वम् अस्ति, तदङ्गीक्रियते। परन्तु तस्मात् पुनः यदा तत्र तद्धितवृत्तेः प्रवेशः जातः, तद्धितान्तस्य तु अस्य अव्ययत्वं नास्ति, तत्तु विशेषणत्वेन एव अस्माकं सविधे लभ्यते। अतः पुल्लिङ्गे कौतस् कुतः, भवान् कौतस् कुतः वर्तते, अर्थात् कुतः कुतः आगतः वर्तते भवान् इत्यर्थः। एवमेव भवन्तौ कौतस् कुतौ स्तः, अर्थात् कुतः कुतः आगतौ स्तः इत्यर्थः। भवन्तः कौतस् कुताः सन्ति, अर्थात् कुतः कुतः भवन्तः आगताः इत्यर्थः। एवं खलु। एवमेव स्त्रीलिङ्गे अपि, स्त्रीलिङ्गे तर्हि पुनः विचारः आगच्छति, टापाभाव्यं वा ङीपाभाव्यं वा इति चेत् तत्र ङीपाभाव्यं कुतः? यथा अणप्रत्ययान्तः एषः कौतस् कुत इति शब्दः, ततः अणप्रत्ययान्तत्वात् तत्र
टिड्ढाणयन्द्वये सच् टिड्ढ अण टित् ढ अण तत्र अणः अपि परिगणनं कृतमस्ति। टिड्ढाणयन्द्वये सचदग्नैमात्र च तय ठक् ठञ् कैङ्कोरपः इत्यनेन सूत्रेण कौतस्कुत इति शब्दः अणप्रत्ययान्तः इति कृत्वा तस्मात् तत्र ङिप्रत्ययः भविष्यति स्त्रियाम्। अतः स्त्रीलिङ्गे कौतस्कुती भवति अथवा त्वम् इति प्रयोगः कर्तव्यः। द्विवचने कौतस्कुत्यौ भवतः भवत्यौ स्तः, बहुवचने कौतस्कुत्यः भवत्यः स्तः भवत्यः सन्ति इति प्रयोगः तत्र ज्ञातव्यः। समीचीनम्। अतः एषा विशिष्टा व्यवस्था मया अद्य एव चिन्तिता वस्तुतः। एतावता मम बुद्धौ भ्रमः आसीत् यत् कौतस्कुतः इति अपि अव्ययमेव अस्ति। न, कथं? तत्र तु तद्धितशक्तिः अस्ति भोः। तद् अधुनैव पाठसमये एव सा शङ्का उत्पन्ना, तस्याः मया परिहारः अपि प्राप्तः। किञ्च वाचस्पत्यकोशे कौतस्कुत इति शब्दः त्रिलिङ्गः, नाम त्रिषु लिङ्गेषु वर्तते, अतः एव तत्र त्रिषु लिङ्गेषु इत्युक्तं। न समाधानं सर्वमपि पुरतः वर्तते, परन्तु कदाचित् तथा सामान्येन विचारः न कृतः, अद्य कृतः, अतः महान् कश्चन आनन्दः अन्तः अनुभूयते। अर्थात् परिचितस्य एव प्रयोगस्य कश्चन भेदः अद्य स्फुटः अभूत् इति। समीचीनं। तर्हि अग्रे तर्हि कौतस्कुतः इति शब्दविषये अस्माभिः कश्चन विशेषः अत्र स्पष्टीकृतः। अग्रे तत्र शब्दः वर्तते पठितः यः मूले सर्पिष्कुण्डिका इति। नैव ततः पूर्वमेका पङ्क्तिः इतोपि अस्ति कौतस्कुत इति शब्दविषये व्याख्यायां। तां पङ्क्तिमपि पठामः। का पङ्क्तिः अस्ति? कथयति अत एव निपातनात् अव्ययात्यपु इति न। अग्रे तद्धितेषु विधानम् अस्माभिः पठिष्यते। तत आगतः इत्यादिषु अर्थेषु तत्र अव्ययशब्दात् त्यप् इति तद्धितप्रत्ययः पठ्यते। यथा इह शब्दात् त्यप् प्रत्ययः इहत्यः, अमा शब्दात् त्यप् प्रत्ययः अमात्यः, क्व शब्दात् त्यप् प्रत्ययः क्वत्यः इत्यादीनि रूपाणि भवन्ति। कुत्र शब्दात् त्यप् प्रत्ययः, कुत्र इति अव्ययात् त्यप् प्रत्ययः, एतानि सर्वाणि मया अव्ययानि एव उच्यमानानि सन्ति। क्व इह अमा इत्यादीनि। क्वत्यः कुत्रत्यः, तर्हि तत्र त्यप् प्रत्ययः वक्ष्यते अग्रे। तर्हि प्रकृतेपि अण कथं? यतः अस्माभिः यस्मात् कृतद्विवचनात् कृतद्वित्वात् अणप्रत्ययः विहितः तद् अव्ययमेव खलु कुतस् इति। तर्हि तस्मात् तत्र अव्ययात्यपि इति अग्रे यद्विधानं तद्धितेषु उक्तं वर्तते, तर्हि यत्र त्यप् कुतः कृतः, अण कुतः न कृतः? यतः त्यप् यदि क्रियेत तर्हि कौतस्कुतः इति रूपं न लप्स्यते। किं रूपं लप्स्यते? कौतस्कुत्यः। त्यपः तत्र श्रवणं स्यात्। एवं किल? अतः तत्र त्यपः श्रवणवशात् तत्र अपेक्षितं रूपं यत् श्रूयते तन्न खलु लप्स्यते कौतस्कुतः। तर्हि कथं तस्य परिहारं कथयति? अत एव निपातनात् अव्ययात्यपिति न, नाम अस्मिन् गणे सूत्रकारेण कौतस्कुतः इति शब्दः पठितः। तत्र त्यपः अभावः, अणः च भावः निपातितः। अर्थात् त्यप् न भवति परन्तु अण एव तत्र भवति। यद्यपि सत्यम् अव्ययात्यपिति उक्तं वर्तते, परन्तु प्रयोगः अस्ति कौतस्कुतः इति। अतः तत्र अव्ययात् कौतस्कुतस् इति अव्ययात् अण निपातितः वर्तते। तत्र निपातनञ्च किं भवति इति क्षय्यजय्यौ शक्यार्थ इत्यतः आरभ्य बहुषु सूत्रेषु वयं पठन्तः स्मः।
सिद्धप्रक्रियस्य साक्षात् पठनं निपातनम् एवं खलु। तर्हि प्रकृते अपि प्रकृते गणे कौतस्कुतः इति शब्दस्य निपातनवशात् अर्थात् अथवा पाठसामर्थ्यात् त्यप् न भवति, प्रकृते अण एव भवति। अन्येभ्यः अव्ययेभ्यस्तु त्यप् एव भवति, यथा इहत्यः, क्वत्यः, कुत्रत्यः, अमात्यः इत्यादिषु। समीचीनम् इति काचित् पङ्क्तिः इतोपि या अवशिष्टा आसीत् सापि स्पष्टीकृता कौतस्कुतः इति शब्दविषया भवतु। अग्रे कथयति सर्पिष्कुण्डिकेति। तत्र व्याख्याता कथयति अत्र इणः परत्वात् षत्वं नाम तत्र का स्थितिः भवति? सर्पिषः कुण्डिका, सर्पिष्कुण्डिका। तत्र कुण्डिका नाम पात्रविशेषः। मम प्रान्ते हिमाचलप्रदेशे पाषाणस्य एकं स्थूलपात्रं निर्मान्ति। तत्र व्याघरणसामग्र्याः सम्पेषणाय तत्र काष्ठदण्डेन पेषणं क्रियते तस्मिन्। तस्य तत्र नाम वर्तते कुण्डी इति। तर्हि कदाचित् कुण्डिका इति संस्कृतादेव तत्र पहाडीभाषायामपि सः शब्दः सङ्क्रान्तः, कुण्डी इति। अस्तु, तर्हि प्रकृते अपि यः विसर्गः वर्तते, प्रकृतेपि सः शब्दः स्वीकृतः कुण्डिका इति। तर्हि सर्पिषः कुण्डिका अर्थात् घृतस्य पात्रविशेषः। सर्पिः अर्थात् घृतं नपुंसकलिङ्गे भवति रूपम्। तत्र स्थितिः नाम समासादिकं कृत्वा स्थितिः तत्र लभ्यते। सर्पिस् कुण्डिका, सकारस्य रुत्वं ससजुषोरुः इत्यनेन, खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः। सर्पिः कुण्डिका, अत्र यः विसर्गः लब्धः वर्तते सः विसर्गः इणः परः वर्तते। कुतः? पकारात् परतः, नाम सर्पिस् इति शब्दे पकारात् परतः इण वर्तते, ततः परतः विसर्गः वर्तते। एवं खलु? अतः तस्य विसर्गस्य षत्वं भवति। केन? कस्कादिषु पाठेन, कस्कादिगणे पाठसामर्थ्येन। कुतः तत्र पाठः कर्तुम् आपतितः? यतः विसर्जनीयस्य सः इति सत्त्वस्य बाधं कृत्वा कुप्वोः कफौ च इति अत्र प्राप्यमाणम् आसीत्। तस्य प्राप्तिर्मा भूत् इति एतदर्थं तत्र तस्य विसर्गस्य षत्वमेव भवतु एतदर्थं सर्पिष्कुण्डिका इति पाठः कस्कादिगणे पठ्यते। अतः सर्पिष्कुण्डिका इत्येव उच्यते। सर्पिः कुण्डिका, सर्पिः कुण्डिका इति वा प्रयोगः अशुद्धः। अग्रे कथयति एवं धनुष्कपालं चतुष्कपालम् इत्यत्रापि। मूले एकं पठितवान् खलु, अन्यम् अपि शब्दम् अथवा अन्यदपि पदं धनुष्कपालम् इति। तत्र धनुषः कपालम् इति विग्रहः भवति। समासे तु धनुष्कपाल इति स्थितिः लभ्यते। सकारस्य विसर्गः पूर्ववत् आदौ रुत्वं ससजुषोरुः इति सूत्रमग्रे पठिष्यते, एतावता न पठितं वर्तते। तदनन्तरं तस्य विसर्गः खरवसानेर्विसर्जनीयः किं लभ्यते? धनुः कपालम्। अत्रापि विसर्जनीयस्य सः इति प्रबाध्य कुपोः कफौ च इति प्राप्तं भवति, परन्तु तन्नापेक्षितमिति कृत्वा तस्य बाधनाय अस्य शब्दस्यापि वयं गणे अन्तर्भावं कुर्मः, कस्कादिगणे अन्तर्भावं कुर्मः। अत्र यः विसर्गः सः अपि इणः परतः। कुतः? उकारः इण प्रत्याहारे अन्तर्भवति इत्यतः।
अतः तत्र सः विसर्गः षत्वं लभते गणे पाठसामर्थ्यात्। धनुष्कपालम् इत्येव प्रयोगः अस्माभिः क्रियते। समीचीनम्। व्याख्यात्रा उक्तं चतुष्कपालम् इत्यत्रापि। चतुष्कपालम् इत्यत्रापि अस्माकं षत्वम् अपेक्षितम्। अतः तस्यापि अस्मिन् गणे तत्र पाठः अन्तर्भाव्यते। अतः तत्र षत्वं साध्यते इति। एवं खलु। भवतु, अग्रे पश्यामः। व्याख्याता कथयति ननु कस्कादिगणे कांस्कान् इत्यस्य पाठाभावात् कथं सत्वं। नाम यद्यपि एकः गणपाठः यः मया दृष्टः, यः पठितः आरम्भे, कस्कादिषु इति सूत्रस्य आरम्भे तत्र कांस्कान् इति शब्दः दृष्टः, परन्तु मूलतः कस्कादिगणे कांस्कान् इति शब्दः न पठितः वर्तते। तत्तु आकृतिगणः, अतः केनचित् तत्र सः शब्दः अपि पठितः। वयमपि तादृशं शिष्टप्रयोगं तत्र पठितुं शक्नुमः, परन्तु सूत्रकारेण तु साक्षात् तत्र कांस्कान् इति शब्दः न पठितः। पश्चात् तस्य आकृतिगणत्वं मत्वा कैश्चित् तत्र सः शब्दः योजितः। वस्तुतः मूलतः तत्र सः शब्दः नास्ति इति अभिप्रैति व्याख्याता। समीचीनम्। अतः कांस्कान् इति नाम तत्र साक्षात् न दृश्यते कस्कादिगणे शब्दः अथवा एतत् पदं, तर्हि प्रकृते सत्वं कथं, केन? नाम कस्कादिषु इति गणे पाठसामर्थ्यात् कथं वा सत्वं मन्यामहे, तत्र कांस्कान् इति शब्दस्तु न दृश्यते खलु इति। तत्र उच्यते किम्, आकृतिगणोऽयं, नाम अयं गणः आकृतिगणः वर्तते भोः। कथयति एवञ्च कस्कादित्वादेव कांस्कान् इत्यत्र सत्त्वसिद्धेः सम्पुङ्कानाम् इत्यत्र कान् ग्रहणं न कर्तव्यमिति भावः। समीचीनं। नाम आकृतिगणः नाम एवं जातीयाः अन्येपि शब्दाः अथवा अन्येपि प्रयोगाः दृश्यन्ते यदि शिष्टप्रयोगाः, येषु इणः परतः षत्वम्, अनिणः परतः च सत्वं दृश्यमानं वर्तते, तर्हि तेषां वयम् अत्र अन्तर्भावं कर्तुं शक्नुमः। स च प्रयोगः कांस्कान्। अतः तत्र लाघवदृष्ट्या अस्मिन् गणे एव तस्य पाठस्यापि अन्तर्भावः अनुमन्यताम्। किमर्थं सम्पूङ्कानां सो वक्तव्यः इत्यत्र कान् ग्रहणं कर्तव्यम्। अतः तत्र सम्पुमोः सः वक्तव्यः इत्येव वार्तिकं भवतु, तत्र कान् ग्रहणं न कर्तव्यम्। यथा एवं सिद्ध्यति यदि, तर्हि तत्र कुतः कान् ग्रहणस्य आवश्यकता, गौरवं न कर्तव्यम् इति। सम्यक्। आम्, कांस्कान् इति गणे पाठः कर्तव्यः यदि, तर्हि तत्र पाठः अपि च कांस्कान् इति वार्तिके कान् ग्रहणस्य कानः ग्रहणम् उभयमपि समानं खलु, गौरवं न भवति खलु इति चेत् तर्हि यथेष्टं पक्षः आश्रयितुं शक्यते। वार्तिकेनापि सत्वं वक्तुं शक्यते, अथवा प्रकृते गणे पाठसामर्थ्यादपि सत्वं वक्तुं शक्यते, षत्वं न सत्वं। परन्तु अयमपि पक्षः, गणे पाठः साक्षात् न पठनीयः, गणस्य आकृतिगणत्वादेव तत्र सत्त्वविधानम् अवगन्तव्यं, तावदेव। नाम गणे शब्दस्य पाठः अथवा कांस्कान् इत्यस्य साक्षात् पाठस्य अपेक्षा नास्ति, तत्र तस्य अन्तर्भावमात्रं चिन्त्यं ततः एव तत्र सत्त्वविधानं साधनीयम्। अतः एतादृश चिन्तने लाघवं खलु भवति। अतः गणे एव पाठविधानम् अथवा अस्य पाठस्य अस्य कांस्कान् इति शब्दस्य गणे एव अन्तर्भावमात्रेण सत्त्वविधानं भवतु, तत्र कान् ग्रहणं न कर्तव्यम् इति
तत्र व्याख्यात्रा प्रतिपाद्यमानं वर्तते। यद्यपि मूलं दृष्ट्वा तु साक्षात् कानग्रहणं खण्डितं प्रत्याख्यातम् इति सद्यः मूलं दृष्ट्वा वक्तुं न शक्नुमः। यतः तत्र तु किमुक्तं, कस्कादिषु च इति सूत्रस्य आरम्भात् पूर्वं किमुक्तं, यद्वा तावदेव उक्तम्, अन्यत् न किमपि उक्तम्। अर्थात् अथवा इति कानग्रहणं नापेक्षितम् अथवा न कर्तव्यम् इति साक्षात् नोक्तम्। आम्, कौमुद्याः भट्टोजीदीक्षितेन कृतायां व्याख्यायां प्रौढमनोरमायां कानग्रहणं खण्डितं प्रत्याख्यातं वा इति तु तत्र द्रष्टव्यम्, अथवा भाष्ये अत्र का दृष्टिः तत्सर्वं द्रष्टव्यं। परन्तु भाष्यादीनामेव सिद्धान्तान् आदाय व्याख्याता कथितवान् स्यात् इति सद्यः विश्वसीमः। स्वयं पूर्णतया सिद्धान्तज्ञानाय तान् उद्ग्रन्थान् अपि द्रक्ष्यामः। सद्यः तु तद्विषये चर्चा न क्रियते, यतः वयं सद्यः मूलम् आदाय तत्र व्याख्यानं पुरस्कृत्य च एव समन्वयनं कुर्याम। भवतु। तत्र तत्त्वबोधिनीकारमेकवारं पश्यन्तु। कस्कादिषु सम्पुङ्कान् इति पठित्वा सर्वमपि वार्तिकं त्यक्तुम् अशक्यं। पुंस्कोकिलः इत्यादौ इणः परत्वेन विसर्गस्य षत्वप्रसङ्गात्, किन्तु कानग्रहणमिव संग्रहणं वार्तिके त्यक्तुं शक्यम् इत्यन्ये। तत्र कश्चन अन्यः विचारः प्रचलति। आम्, कानग्रहणमपि त्यक्तुं शक्यते इति प्रतिपादितं वर्तते, बहुभिः प्रतिपादितं वर्तते। भवतु नाम इति एतावान् विशेषः कस्कादिषु च इति सूत्रस्थः अत्र सम्पन्नः भवति। एवं किल। एवञ्च एतेन प्रकृते तदेव कुप्वोः कप्पौ च कानाम्रेडिते इत्यपि खलु सूत्रं पठितमस्माभिः। कानाम्रेडिते कुप्वोः कप्पौ च इति तत्र एतेषां तत्र सम्बद्धः विचारः अपि कांस्कान् इत्यादि शब्दैः सह यः विचारेण यः सम्बन्धः वर्तते तेषां सूत्राणां, सः विचारः अपि अत्र सम्पन्नः भवति। यद्यपि कुप्वोः कप्पौ च इति विसर्गसन्धिप्रकरणे पुनः स्मरिष्यते क्रमानुरोधेण सूत्रं। सद्यः तु अत्र एतावान् विचारः सम्पन्नतां गतः। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते संहितायाम् इति। कथयति इत्यधिकृत्य, नाम संहितायाम् इति संहिता इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। इत्यधिकृत्य अर्थात् अधिकारसूत्रम् इदं भवति। क्व षष्ठाध्याये तत्र कथयति छे च इत्यादि विधीयते इति शेषः। नाम संहितायाम् इति सूत्रसमनन्तरमेव षष्ठाध्याये प्रथमे पादे छे च इति सूत्रमग्रे पठिष्यते। नाम संहिता का जानीमः, परसन्निकर्षसंहिता। तस्यां संहितायामेव छे च इत्यादयः विधयः विधीयन्ते इति शेषः। नाम छे च इत्यादि विधीयते इति शेषः। नाम एवं रीत्या सूत्रस्य अर्थः पूरणीयः इति। तत्र कथयति व्याख्याता, यद्यप्येतत् इको यणचि इत्यत्र एव वक्तव्यं, तथापि सूत्रक्रमानुरोधात् इह उपन्यस्तम् इति। एवं किल। तत्र अस्ति खलु अस्माकम् इको यणचि, तत्रापि सूत्रार्थः कः कृतः भवन्तः पश्यन्तु। नाम इकः स्थाने यण स्यात्,
अचिपरतः इति खलु सूत्रार्थः क्रियते। तर्हि तत्र संहितायाम् इत्यस्य अपेक्षा अस्ति पदस्य, अतः तत्रैव गत्वा खलु इदं पठनीयम्। अत्र मध्ये आगत्य कुतः पठ्यते इति चेत् तत्र उच्यते, तदेव किं कथयति व्याख्याता, तथापि रोधात् इह उक्तं, नाम क्रमस्य अनुरोधमाश्रित्य अयं सर्वः आडम्बर इव भाति वस्तुतः। अत्र कदाचित् ग्रन्थरचनसमये अधुना आगत्य स्मृतवान् संहितायाम् इति सूत्रं कः ग्रन्थकारः, अतः लिखितवान्। यतः सूत्रक्रमानुरोधः यदि स्यात् ग्रन्थकारस्य, तर्हि अन्यत्र किं सूत्रक्रमानुरोधः विस्म्रियते वा, तत्र तस्य विस्मरणं भवति वा इति चेत् न। अन्यत्र तु सूत्रक्रमस्य तत्र भग्नता दृश्यते, नाम प्रक्रियाक्रमः आश्रितः वर्तते। अतः अत्रैव आगत्य सूत्रक्रमः कुतः स्मृतः, नाम 72तमं सूत्रं वर्तते, किं तत्र संहितायां 73तमं सूत्रं वर्तते छे च। अतः सूत्रक्रमानुरोधः पालनीयः। अतः छे च इति यत्र पठिष्यते ततः साक्षात् पूर्वम् इदं सूत्रं पठिष्यते इति कृत्वा अत्र एतादृशं सूत्रक्रमानुरोधम् आदाय सः अत्र लिखितवान्, सूत्रं लिखितवान् इति यदि उच्यते, तर्हि तत् सा युक्तिः तत्र तथा प्रबला न भवति। अतः अत्र एवमेव वक्तव्यं यत् एषः संहितायाम् इति सूत्रस्य प्रकृते यत् उपन्यासं कृतवान् अथवा आरम्भं कृतवान्, तद् दीक्षितः स्वस्वातन्त्र्यमादाय कृतवान्, तावदेव। तत्र किमपि लाजिक् अस्ति, किमपि दृढं कारणमस्ति इति तु द्रष्टव्यं। तत्र नागेशः कथयति संहितायाम् इति, तदनन्तरं कथयति संहिता च स्वारसिकार्थमात्राकालव्यवधानेन कालव्यवायेन उच्चारणं, ततः अधिकार्थमात्राकालेनोच्चारणे एतदधिकारोक्तकार्यव्यावृत्तये इदं, तदधिककालव्यवाये तु न साधुत्वं नापि बोधः इष्यते इति वृद्धाः इति, तेषां शास्त्रविषयता एव नेति भावः। छे च न उक्तवान्, नागेशोऽपि किमपि न उक्तवान्, सः तु अन्यदन्यद् विषयम् उक्तवान्। तर्हि सूत्रक्रमानुरोधात् इति अत्र उक्तम् इति यदि एषः कथयति, कः व्याख्याता, तत्तु न युज्यते। तत्र तत्त्वबोधिनीकारः अपि तदेव कथयन् अस्ति, एतच्च इको एणचि इत्यत्र एव वक्तव्यमपि सूत्रक्रमानुरोधेन अत्रोक्तं। किं भोः, किं सूत्रक्रमानुरोधः एव यदि आदरणीयः अथवा द्रष्टव्यः पालनीयः, तर्हि समग्रामपि कौमुदीम् अष्टाध्यायीक्रमेण एव लिखेत् सः। अतः अयं सुतराम् अत्र लाजिक् एव नास्ति इत्येव अहं कथयामि। इको एणचि इत्यत्र वा कथयति स्म, युज्यते स्म। अपि च भवतु नाम, तर्हि अत्र किं वक्तव्यं, सूत्रक्रमानुरोधः मया अत्र पालनीयः, मया अत्र पालनीयः अथवा क्व पालनीयः इत्येतस्मिन् विषये अपि एषः ग्रन्थकारः स्वतन्त्रः, यतः तस्य स्वकीयः ग्रन्थः एषः। अतः सः यथा इच्छति तथा निर्माणं कुर्यात्, समीचीनम्। अतः इदम् अधिकारसूत्रम् अत्र अस्माभिः बुद्धौ स्थापनीयम्। इतः आरभ्य, अर्थात् पश्यन्तु, एतत् सूत्रं 72तमं सूत्रं भवति। इतः आरभ्य तत्र अनुदात्तं पदमेकवर्जमिति एकं सूत्रं षष्ठाध्यायस्य 250-100तमं सूत्रं वर्तते, तावत्पर्यन्तम् अस्य सूत्रस्य अधिकारः भवति। तदत्र नोक्तं, तद् वृत्तौ दृष्ट्वा मया उक्तम्। एवं उत्तरोत्तरं यदा पठिष्यामः वयं तदा च स्पष्टः विषयः भविष्यति। एवञ्च अद्यतनपाठस्य अत्रैव उपसंहरणं कुर्मः, अत्रैव मङ्गलाचरणं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च हल्सन्धिप्रकरणस्यास्य एषः तत्र 22 पाठः अथवा 22तमः पाठः सम्पन्नतां गतः।
नमः सर्वेभ्यः श्रोतृभ्यः।